भगवान की। ओम श्री परमात्मने नमः। अथ षष्ठो अध्यायः। श्री भगवान उवाच कर्म फलम् श्री च योगी च निर्न चाक्रिय यं सन्न्यासमिति पांडव न्यः संकल्प योगी कश्चन प्रोक्षो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यै समकारणमुच्यते कृन्द्रियार्थेषु अनुसज्जते स्वसङ्कल्पसन्न्यासी कारूढस्तदोच्यते वेदात्मनात्मानं नात्मानम् अवसादये आत्मैव यात्मनो बन्धु प्रात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्वैवात्मना अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रु चित्तात्मनः प्रशान्तस्य शीतोष्ण सुख दुःखेषु तथा मानापमानैः ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्च सुरेन्मित्रार्युदासीन मध्यस्थ द्वेष्य साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते युञ्जीत सततमात्मानं रहसि स्थित एकाकी यत चित्तात्मा निराशीरपरि शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः न तुच्छ्रितं नातिनि चैलाजिन तत्रैकाग्रं मनः कृत्वा यत् चित्तेन्द्रियक्रिया उपविश्यासने युञ्जात् योगमात्मविशुद्धि समं कायशिरोवृत्त शनासिकाग्रं स्वं दिशश्चानवलोकयन्त्यात्मनः ब्रह्मचारी व्रते स्थित मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः जन्यैवं सदात्मानं मनसः किं निर्वाण परमा मत्संस्थामधिगच्छ नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नुति स्वप्नशीलस्य जाग्रतो नैव च युक्ताहार विहारश्च युक्तचेष्टस्य युक्तस्वप्नावबोधस्य भवति दुःखः आत्मन्येवावतिष्ठते निष्क्रियः सर्वकाम युक्त इत्युच्यते तदा दीपो निवातस्थो नेङ्गते स्वोपमास यनो यत चेतस्य यतो योगमाप्नोति तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैव स्थितश्चलति तद्वत् यं लब्ध्वा च परं न मन्यते नाधिकं तत् यस्मिन् स्थितो न दुःखे गुरुणापि विचाल्यते दुःखसंयोग वियोगं योगः स निश्चयेन योक्तव्य योगो निर्विण्ण चेत् संकल्प प्रभवान् त्यक्त्वा सर्वान्
मनसैवेन्द्रियग्रामं विनियम्य समन्ततः वेद बुद्ध्या धृते गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्ति तस्ततो नियम्यैतदात्मन्यैव सन्ततमनसं ह्येनं योगिनां सुखमुत्तमति सन्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नैवं सदा कल्मष सुखेन ब्रह्म संस्पर्शमत्यन्तं सुखमाश्नुते भूतस्थमात्मानं सर्वभूतानि चात्मनि इच्छते योगयुक्ता सर्वत्र समभूत् यो मां पश्यति सर्वत्र सर्वं च मयि पश्य तस्याहं न प्रणश्य स च मे न प्रणश्यति सर्वभूतस्थितं यो भजते तत्त्वमाम् सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतिः। अर्जुन वाच योऽयं योगस्त्वया प्रोक्तः सामेन मधुसूदन एतस्याहं न पश्ये चञ्चलत्वात् स्थितिं चञ्चलं हि मनः कृष्ण बलवदृढं तस्याहं निग्रहः वायोरिव सुदुष्करः महाबाहो मनो दुर्निग्रहं अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना दुष्प्राप्य इति मे वश्यात्मना तु यतता शक्यो वाप्तुमुपायते। अर्जुन वाच अयते श्रद्धयो योगाच्चलितमानस अप्राप्य योगसंस्थां कृष्ण गच्छति तच्चिन्नो भयभेद भ्रष्टश्चिन्नान् भ्रमे नश्यति अप्रतिष्ठो विमूढो ब्रह्मणः एतन्मे संशयम् चेतुमहर्षिः त्वदन्य संशयस्य चेतान्नयुज्यते अन्वाच पार्थ नैवेह विनाशस्तस्य न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकनुषित्वा शाश्वती शुचीनां श्रीमतां योगभ्रष्टोऽभिजायते योगिनामेवं कुले भवति धीमहि एतद्धि दुर्लभं लोके जन्म यत् तं बुद्धिसंयोगं लभते पूर्वते यतते च ततो भूय संशेतो गुरु तेनैव हीयते एव जिज्ञासुरपि योग शब्दब्रह्माति प्रयत्तमानस्तु योगी संशुद्ध किल अनेक जन्म संस्याति परां गतिम् तपस्विभ्योऽधिको ज्ञानिभ्योऽपि कर्मिभ्यश्चाधिको योग तस्माद् योगी योगिनामपि सर्वेषां मद्गतेनान्तरात्मनः धामान् भजते यो मत श्रीमद्भगवत गीता
संयम योगो नाम षष्ठोऽध्यायः। हरि ओम तत्सत। ओम तत्सत। बोल श्री कृष्ण चंद्र भगवान। ओम श्री परमात्मने नमः। अथ सप्तमो अध्याय। मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। यज्ज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये। यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः। भूमिरापूर्णलो वायु खं मनो बुद्धिरेव च। अहङ्कार इत्ययं भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्या प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो य एदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारयेत्। अहं कृतस्नस्य जगत् प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो। प्रणवः सर्ववेदे शाब्दखे पौरुषं दिशु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावः। जीवनं सर्वभूतेषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनाम। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। जैव सात्विका भावा राजसास्तामसाश्च ये। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमवैर्भावैः तेभिः सर्वमिदं जगत्। मोहितं न विजानन् मामेभ्यः परमाभ्यः। दैवी हेषा गुणः मम माया दुरत्यय। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो प्रपद्यन्त्यन्नरः। मायया प्रहृतया आसुरं भावमाश्रित्य। चतुर्विधा भजन्ते जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थः ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशिष्ट। प्रियो हि ज्ञानिनोऽस्म्यहं सच्च ममस्ति। उदारा सर्वैः आस्थितः स हि योक्ता मामेवानुत्तमां गतिम्। बहूनां जन्मनां ज्ञानवान् मां प्रपद्यते। वासुदेव सर्व स महात्मा सुदुर्लभ। कामस्तैस्तैरितज्ञां प्रपद्यन्त्यन्यदेवता। प्रकृत्या नियता स्वया यो यां यां तनुं श्रद्धयार्चितुमिच्छति। तस्य तस्याचलां तामेव विदधामि। शक्तया श्रद्धया युक्तो तस्याराधनमे लभते च ततः काम मय्येव विहितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधम्। देवान् देवयजो यान् मद्भक्ता यान्ति माम्।
अव्यक्तं व्यक्तिमापन्न मन्यन्ते मामभूत् परं भावमजानन्तु ममाव्ययमनु न प्रकाश सर्व योगमाया समावृता मूढोऽयं न विजानाति को मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूत् मातु वेद न कश्चन चाद्वेषसमुत्थेन द्वन्द्वमोहेन भाति सर्वभूतानि कौन्तेय सर्गे यान्ति परन्तप येषां त्वन्तगतं त्वं जनानां पुण्यकर्म ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढ मरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदो कृष्ण मध्यात्मं कर्म च साधिभूताधिदैवं साधियज्ञं च ये प्रयाणकालेऽपि च मां ते विदुर्युक्तचित् ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्या योग शास्त्रे श्री कृष्ण विज्ञान योगो नाम सप्तमो हरि ओम तत्सत बोल श्री कृष्ण चंद्र भगवान की ओम श्री परमात्मने नमः अथाष्टमो अध्यायः अर्जुनोवाच किं तद् ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्त किमुच्यते अधियज्ञ कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं श्रीनियतात्मभिः श्रीभगवानुवाच तं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते स्वभावोद्भव करो कर्म संगीतम् अधिभूतं क्षरो पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेव देहि देह अन्तकाले च मामेव स्मरण मुक्त्वा कले यः प्रयाति मद्भावं याति नास्त्यत्र संशयः यं यं पापि स्मरन् त्यज्यत्यन्ते कलेव तं त्वमेवैति कौन्तेय सदा तद्भावभाव तस्मात् सर्वेषु कामेषु मामनुस्मरयुः मय्यर्पितमनो बुद्धिर्यस्य संशयं न्यासयोगयुक्ते चेतसा नान्यः परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराण मनुशासितार मनोरणीया समनुस्मरेत् सर्वस्य दाता रमचिन्त्य रूप मादित्यवर्णं तमसः परस्त प्रयाण काले मनसाचलेन भक्त्या युक्तो योगबलेन भ्रुवोर्मध्ये प्राणमावेशितं सतं परं मोपैति दिव्यं यदक्षरं वेदविदो वदन्ति वीतरागा दीक्षन्तो ब्रह्म पद वाराणि संयम्य निरोध्य च मूर्धन्याधायात्मनः प्राणमास्थितो योगधारण ओमित्रं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं
स याति परमम् योग स्मरण योग न पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्म भुवनाल्लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यंत महार्यात् ब्रह्मणो विदु रात्रिं युग सहस्रं तेहो रात्र विदो जन व्यक्तय सर्व प्रभवत्यहर व्यक्त संज्ञ के भूतग्राम सएवायम् प्रलीयते रात्र्यागमे वश पार्थ प्रभवत्यरागमे तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातन यशः सर्वेषु नास्यत्सु न विनश्यति व्यक्तोऽक्षर इत्युक्तः न निवर्तन्ते तद्धाम परमं मम स पर पार्थ भक्ता लभ्यस्त्वनन्य यद्यन्तानि भूतानि येन सर्वमिदं तत् यत्र काले त्वनावृत्ति मा वृत्तिं चैव योग प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ षण्मासा उत्तरायणं प्रयाता गच्छन्ति ब्रह्म ब्रह्म विदो जन धूमौ रात्रिस्तथा कृष्ण षण्मासा दक्षिणा तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्त शुक्ल कृष्णे गतिरेते एकया यात्यनावृत्ति मन्यया वर्तते पुनः नैति श्रुति पार्थ जान् मुह्यति कश्चन सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यं प्रदिष्टम् आप्तेति तत्सर्वं त्वायोगी परं स्थाति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीता श्रोपनिषदसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ब्रह्मयोगो नाम अष्टमो अध्यायः हरि ओम तत्सत् हरि ओम तत्सत् बोल श्री कृष्णचंद्र भगवान ओम श्री परमात्मने नमः अथ नवमो अध्यायः श्री भगवान उवाच तुते गुह्यतमं प्रवक्ष्याम्यहम् ज्ञानं विज्ञान सहितं यस्यात्वा मोक्षसे राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्मे सुसुखं कर्तुमव्ययम् अश्रद्धानः पुरुषः धर्मस्यास्य अप्राप्य मां निवर्तन्ते सर्वत्मनि त्वया तत्मिदं सर्वं जगद्व्यक्तमूर्तिना मतस्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मतस्थानि भूतानि पश्य मे योगमैश्वरम् न च भूतस्थो ममात्मा भूतभावन यथाकाशस्थितो नित्यं वायु सर्वत्र गोम तथा सर्वाणि भूतानि मत्स्थानीत्युपधारये
भूतानि कौन्तेय किं यान्ति मामिकम् कल्पक्षये पुनस्तानि कल्पादौ विसृजामि प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः ममिमं कृष्ण मवशं प्रकृतिर्वस् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय वदासीन मसक्तं तेषु कर्मसु त्यक्षेण प्रकृति सूयते सचराचर हेतुनानेन कौन्तेय जगद्विपरिवर्तते मूढा मानुषीं तनुमाश्रितम् भावमजानन्तो मम भूतमहेश मोघाशा मोघकर्म मोघज्ञानाविषये राक्षसीमासुरीं प्रकृतिमोहिनीं स्थिता नस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्यन्तस्य मां नित्ययुक्ता उपासते येन ते यजन्तो मामुपासते येन पृथक्त्वेन बहुधा विश्वतो कार्यं यज्ञ स्वधाहमहमौष मन्त्रोऽहमहमेव महामग्निरहं पिताहमस्य जगतो धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्साम यजुरेच गतिर्वर्ता प्रभु निवास शरणं प्रभव प्रलयस्थानं स्थानं बीजमाप्य पाम्यहमहं वर्षं निगृह्णामि उत्सृजामि अमृतं चैव मृत्युश्च सदसच्चाहमर्ज त्रैवेद्या मां सोमपापूतपाप यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन् ते पुण्यमाशाद्य सुरेन्द्रलोका मश्नन्ति देव्या त्वं भुक्त्वा स्वर्गलोकं विशाल क्षिण्णे पुण्ये मर्त्यलोकं विशन् एवं त्रयीधर ममनो प्रपन्ना गतागतं कामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यवियुक्तां योगक्षेमं वहाम्य इत्यन्यदेवता भक्त्या तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अङ्गी सर्वयज्ञान् भोक्ता च प्रभुरेव न तु मामभिजानन् तत्त्वेन तश्च्यवन्ति ते यान्ति देवभृतानि पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्य यान्ति मद्याजिनोऽपि पत्रं पुष्पं फलं तोयं भक्त्या प्रयक्षति तदहं भक्त्युप्रहृतमश्नामि प्रियतात्मन् यतोऽसि यदश्नासि यजुहोसि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् अशुभफलैरेवं मोक्षसे कर्मवत् संन्यासयोगयुक्तात्मा शशि समोहं भूतेषु ये पठन् मां भक्त्या मयि ते तेषु चाप्य अपि चेद् सुदुराच भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यग् व्यवसितो हि स क्षिप्रं भवति धर्मात्मा
शाश्वच्छान्ति निगच्छति कौन्तेय प्रतिजानीहि नामे भक्त प्रण मां हि पार्थ व्यपाश्रित्य एषु पापयो स्त्रियो वैश्यास्तथा सूत्र तेऽपि यान्ति पराम् किं पुनर्ब्राह्मण पुण्या भक्ता राजस्व अनित्यमसुखं लोकमिमं प्राप्य भजस्व मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मे वश्यसि युक्त्वैव मात्मानं मत्परायण। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्या शास्त्रे श्री कृष्ण अर्जुन संवादे विद्याराज गुह्य योगो नाम अध्याय। हरि ओम तत्सत। हरि ओम। बोल श्री कृष्ण चंद्र भगवान